पश्यज्ञा युक्ता यदि भवति शक्तः प्रभवितुम् न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराध्याम् हरिहर विरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृत पुण्यः प्रभवति तनीयां सम्पांसुं तव चरणपङ्केरुहभवं विरिञ्चिः सञ्चिन्वन् विरचयति लोकान् विकलं वहत्येनं शौरिः कथमपि सहस्रेण शिरसा हरः संक्षुभ्यैनं भजति भसितो धूलन विधिम् अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्यस्तबकमकरन्द्रश्रुतिझरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति त्वदन्यः पाणिभ्याम् अभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवरा भीत्यभिनया भयात्रातुं दातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव हि चरणावेव निपुणौ हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननी पुरा नारी भूत्वा पुररिपुमपि क्षोभमनयत् स्मरोपित्वा नत्वा रतिनयनलेह्येन वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महताम् धनुः पौष्पं मौर्वी मधुकरमयी पञ्चविशिखाः वसन्तः सामन्तो मलयमरुदायोधनरथः तथाप्येकः सर्वं हिमगिरिसुते कामपि कृपाम् अपाङ्गात्ते लब्ध्वा जगदिदमनङ्गो विजयते क्वणत्काञ्चीदामा करिकलभकुम्भस्तननदा परीक्षीणा मध्ये परिणत शरच्चन्द्रवदना धनुर्बाणान् पाशं शृणिमपि दधानाकरतलैः पुरस्तादास्तां नः पुरमथितुराहो पुरुषिका सुधा सिन्धोर्मध्ये सुरविटपि वाटी परिवृते मणिद्वीपे नीपोपवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयां भजन्ति त्वां धन्याः कतिचन चिदानन्दलहरी महीं मूलाधारे कमपि मणिपूरे हुतवहम् स्थितं स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि मनोपिभ्रूमध्ये सकलमपि भित्त्वा पुलपथम् सहस्रारे पद्मे सहरहसि पत्या विहरसे सुधाधारा सारैः चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नाय महसः अवाप्य स्वां भूमिं भुजगनिभमध्युष्टवलयं स्वमात्मानं कृत्वा स्वपिशिकुलकुण्डे कुहरिणी चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोः नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशत् वसुदलकलाश्रत्रिवलयत्रिरेखाभिः सार्धं तव शरणकोणाः परिणताः त्वदीयं सौन्दर्यं
तुहिनगिरि कन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरिञ्चि प्रभृतयः यदा लोकौत्सुक्यात् अमरललनायान्ति मनसा तपोभिर्दुष्प्रापाम् अपि गिरिशसायुज्य पदवी नरं वर्षीयांसं नयनविरसं नर्मसुजडं तवापाङ्गालोके पतितमनुधावन्ति शतशः गलद्वेणी बन्धाः कुचकलशविस्रस्तसिचयाः हठात् त्रुट्यत् काञ्च्यो विगलितदुकूला युवतयः क्षितौ षट् पञ्चाशत् द्विसमधिक पञ्चाशदुदके हुताशे द्वाषष्टिः चतुरधिक पञ्चाशदनिले दिवि द्विषट्त्रिंशत् मनसि च चतुष्षष्टिरिति ये मयूखास्तेषामप्युपरि तव पादाम्बुजयुगम् शरज्जोत्स्ना शुद्धा शशियुतजटाजूटमकुटा वरत्रा सत्राणस्फटिक घटिका पुस्तककरा सकृन्नत्वा नत्वा कथमिव सतां सन्निदधते मधुक्षीरद्राक्षा मधुरि मधुरीणाः फणितयः कवीन्द्राणां चेतः कमलवनबालातपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवति विरिञ्चि प्रेयस्याः तरुणतर शृङ्गारलहरी गभीराभिर्वाग्भिः विदधति सतां रञ्जनममी सवित्रीभिर्वाचा शशिमणिशिलाभङ्गरुचिभिः वशिन्याद्याभिस्त्वां सहजननि सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वा देवी वदनकमला मोदमधुरैः तनुच्छायाभिस्ते तरुणतरणि श्रीसरणिभिः दिवं सर्वामुर्वीम् अरुणिमणिमग्नां स्मरति यः भवन्त्यस्यत्रस्य त्वनहरिणशालीननयनाः सहोवर्ष्या वर्ष्याः कति कति न गीर्वाणगणिकाः मुखं बिन्दुं कृत्वा कुचयुगमधस्तस्य तदधो हरार्धं ध्यायेद्यो हरमहिषिते मन्मथकला स सद्यः संक्षोभं नयति वनिता इत्यति लघु त्रिलोकीमप्याशुभ्रमयति रवीन्दुस्तनयुगा किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसं हृदि त्वा माधत्ते हिमकरशिलामूर्तिमिव यः स सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया तटिल्लेखा तन्वीं तपनशशिवैश्वानरमयीं निषण्णां षण्णामप्युपरि कमलानां तव कलां महापद्माटव्यां मृदितमलमायेन मनसा महान्तः पश्यन्तो दधति परमाह्लादलहरी भवानि त्वं दासे मयि वितर दृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निज सायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्र स्फुट मकुट नीराजित पदाम्
त्वया हृत्वा वामम् वपुरपरितृप्तेन मनसा शरीरार्थं शम्भोः अपरमपि शङ्के हृदमभूत् यदेतत्त्वद्रूपम् सकलमरुणाभं त्रिनयनम् कुचाभ्यामानम्रम् कुटिलशशिचूडालमकुटम् जगत्सूते धाता हरिरवति रुद्रः क्षपयते तिरस्कुर्वन्नेतत् स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वम् तदिदमनुगृह्णाति च शिवः तवाज्ञामालम्ब्य क्षणचलितयोर्भ्रूलतिकयोः त्रयाणाम् देवानाम् त्रिगुणजनितानाम् तव शिवे भवेत्पूजा पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादोद्वहनमणिपीठस्य निकटे स्थिता ह्येते शश्वत् मुकुलितकरोत्तम् समकुटाः विरिञ्चिः पञ्चत्वम् व्रजति हरिराप्नोति विरतिम् विनाशङ्की नाशो भजति धनदो याति निधनम् वितन्द्री माहेन्द्री विदतिरपि सम्मीलितदृशा महासंहारेऽस्मिन् विहरति सति त्वत्पतिरसौ जपो जल्पः शिल्पम् सकलमपि मुद्रा विरचना गतिः प्रादक्षिण्यक्रमणमशनाद्याहुतिविधिः प्रणामः संवेशः सुखमखिलमात्मार्पणदृशा सपर्यापर्यायः तव भवतु यन्मे विलसितम् सुधामप्यास्वाद्य प्रतिभयजरा मृत्युहरिणीम् विपद्यन्ते विश्वे विधिशतमखाद्यादिविशदः करालम् यत्क्ष्वेलम् कबलितवतः कालकलना न शम्भोस्तन्मूलम् तव जननि ताटङ्कमहिमा किरीटम् वैरिञ्चम् परिहर पुरः कैटभभिदः कठोरे कोटीरे स्खलसि च हि जम्भारि मकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते स्वदेहोद्भूताभिः घृणिभिरणिमाद्याभिरभितो निषेव्ये नित्ये त्वाम् अहमिति सदा भावयति यः किमाश्चर्यम् तस्य त्रिनयनसमृद्धिम् तृणयतो महासंवर्ताग्निः विरचयति नीराजनविधिम् चतुष्षष्ट्या तन्त्रैः सकलमभिसन्धाय भुवनम् स्थितस्तत्तत्सिद्धिप्रसवपरतन्त्रैः पशुपतिः पुनस्त्वन्निर्बन्धात् अखिलपुरुषार्थैकघटना स्वतन्त्रम् ते तन्त्रम् क्षितितलमवातीतरदिदम् शिवः शक्तिः कामः क्षितिरथरविशीतकिरणः स्मरोऽहं स शक्रः तदनु च परामारहरयः अमीहृल्लेखाभिः तिसृभिरवसानेषु घटिताः भजन्ते वर्णास्ते तव जननि नामावयवता स्मरं योनिं लक्ष्मीं त्रितयमिदमातौ तव मनोः निधायैके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वाम् चिन्तामणिगुणनिबद्धाक्षवलयाः शिवाग्नौ जुह्वन्तः
सुरभिहृत धाराहुतिशतैः शरीरं त्वं शम्भाः शशिमिहिरवक्षोरुहयुगम् तवात्मानं मन्ये भगवति नवात्मानमनघम् अतः शेषशेषीत्ययमुभयसाधारणतया स्थितः सम्बन्धो वाम् समरसपरानन्दपरयोः मनस्त्वं व्योमत्वं मरुदसि मरुत्सारथिरसि त्वमापस्त्वं भूमिः त्वयि परिणतायां न हि परम् त्वमेव स्वात्मानं परिणमयितुं विश्ववपुष चिदानन्दाकारम् शिवयुवति भावेन बिभृषे तवाज्ञाचक्रस्थम् तपनशशिकोटिद्युतिधरम् परं शम्भुं वन्दे परिमिलितपार्श्वं परचिता यमाराध्यं भक्त्या रविशशिशुचीनाम विषये निरालोके लोके निवसति हि भालोकभुवने विशुद्धौ ते शुद्धस्फटिकविशदं व्योमजनकं शिवं सेवे देवीं अपि शिवसमानव्यवसिताम् ययोः कान्त्या यान्त्याः शशिकिरणसारूप्यसरणेः विधूतान्तर्ध्वान्ता विलसति च कोरीव जगति समुन्मीलत्संवित् कमलमकरन्दैकरसिकम् भजेऽहं सद्वन्द्वम् किमपि महतां मानसचरम् यदालापादष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषात् गुणमखिलमद्भ्यः पय इव तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतम् तमीडे संवर्तम् जननि महतीं तां च समयाम् यदा लोके लोकान् दहति महति क्रोधकलिते दयार्द्राया दृष्टिः शिशिरमुपचारं रचयति तटित्वन्तं शक्त्या तिमिरपरिपन्थिस्फुरणया स्फुरन्नानारत्नाभरणपरिणद्धेन्द्रधनुषम् तव श्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनम् तवाधारे मूले सहसमययालास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्याम् उदयविधिमुद्दिश्य दयया सनाथाभ्यां जज्ञे जनकजननी मज्जगदिदम् गतैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं किरीटं ते हैमं हिमगिरिसुते कीर्तयति यः सनीडे यच्छायाच्छुरणशबलं चन्द्रशकलं धनुःशौनासीरं किमिति न निबध्नाति धिषणाम् धुनोतु ध्वान्तं नः तुलितदलितेन्दीवरवनं घनस्निग्धश्लक्ष्णं चिकुरनिकुरुम्बं तव शिवे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसन्त्यस्मिन्मन्ये बलमथनवाटी विटपिनाम् तनोतु क्षेमन्नः तव वदन सौन्दर्यलहरी परीवाह स्रोतः सरणिरिव सीमन्त सरणिः वहन्ती सिन्दूरम्
प्रबल कबरी भारती मिरद्विषां बृंदैर्बंदीकृतमिव नवीनार्क किरणम् अरालै स्वाभाव्यात् अलिकलभस श्रीभिरलकैः परीतन्ते वक्त्रम् परिहसति पंकेरुहरुचिम् दरस्मेरे यस्मिन् दशनरुचि किञ्चल्करुचिरे सुगन्धौ माद्यन्ति स्मरदहन चक्षुर्मधुलिहः ललाटं लावण्यद्युतिविमलमाभाति तव यत् द्वितीयं तन्मन्ये मकुटघटितं चन्द्रशकलम् विपर्यासन्न्यासात् उभयमपि सम्भूय च मिथः सुधालेपस्यूतिः परिणमति राकाहिमकरः भ्रुवौ भुग्ने किञ्चित् भुवनभयभङ्गव्यसनिनि त्वदीये नेत्राभ्याम् मधुकररुचिभ्याम् धृतगुणम् धनुर्मन्ये सव्येतरकरगृहीतं गतिपतेः प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुमे अहस्सूते सव्यं तव नयनमर्कात्मकतया त्रिया मां वामन्ते सृजति रजनीनायकतया तृतीया ते दृष्टिः दरदलित हेमाम्बुजरुचिः समाधत्ते सन्ध्याम् दिवसनिशयोरन्तरचरे विशाला कल्याणी स्फुटरुचिरयोध्या कुवलयैः कृपाधारा धारा किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते बहुनगर विस्तार विजया ध्रुवं तत्तन्नाम व्यवहरण योग्या विजयते कवीनां सन्दर्भस्तव कमकरन्दैक रसिकम् कटाक्ष व्याक्षेप भ्रमर कलभौ कर्णयुगलम् अमुञ्चन्तौ दृष्ट्वा तव नवरसास्वादतरलौ असूया संसर्गात् अलिकनयनं किञ्चिदरुणम् शिवे शृङ्गारार्द्रा तदितरचने कुत्सनपरा सरोषा गङ्गायां गिरिशचरिते विस्मयवती हराहिभ्यो भीता सरसिरुह सौभाग्यजयिनी सखीषु स्मेराते मयि जननि दृष्टिः सकरुणा गते कर्णाभ्यर्णम् गरुत इव पक्ष्माणि दधति पुराम्भेतुश्चित्तप्रशमरसविद्रावणफले इमे नेत्रे गोत्राधरपतिकुलोत्तं सकलिके तवा कर्णा कृष्टस्मरशरविलासं कलयतः विभक्तत्रैवर्ण्यं व्यतिकरितलीलाञ्जनतया विभाति त्वन्नेत्रत्रितयमिदमीशानदयिते पुनः स्रष्टुं देवान् द्रुहिणहरिरुद्रानुपरतान् रजः सत्त्वं बिभ्रत् तम इति गुणानां त्रयमिव पवित्री कर्तुं नः पशुपतिपराधीन हृदये दयामित्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि सम्भेदमनघम् निमेषोन्मेषाभ्याम् प्रलयमुदयं याति जगति तवेत्याहुः सन्तो
धरणिधर राजन्यतनये त्वदुन्मेषा जातम् जगदिदमशेषं प्रलयतः परित्रातुं शङ्के परिहृतनिमेषास्तव दृशः तवापर्णे कर्णे जपनयन पैशून्यचकिता निलीयन्ते तो ये नियतमनिमेषाशफरिकाः इयं च श्रीर्बद्धच्छदपुटकवाटं कुवलयम् जहाति प्रत्यूषे निशि च विघटय्य प्रविशति दृशा द्राघी यस्य दरदरित नीलोत्पल रुचा दवीयां संदीनं स्नपय कृपया मामपि शिवे अनेनायं धन्यो भवति न च ते हानिर्यता वने वा हर्म्येव समकर निपातो हिमकरः अरालन्ते पालीयुगलमकराजन्यतनये न केशामाधत्ते कुसुमशरकोदण्डकुतुकम् तिरश्चीनो यत्र श्रवणपथमुल्लङ्घ्य विलसन् अपाङ्गव्यासङ्गो दिशति शरसन्धानधिषणाम् स्फुरद्गण्डा भोगप्रतिफलितताटङ्कयुगलम् चतुश्चक्रम् मन्ये तव मुखमिदम् मन्मथरथम् यमारुह्यद्रुह्यत्यवनिरथमर्केन्दुचरणम् महावीरो मारः प्रमथपतये सज्जितवते सरस्वत्या सूक्तीः अमृतलहरी कौशलहरीः पिबन्त्या शर्वाणि श्रवणचुलुकाभ्यामविरलम् चमत्कारश्लाघाचलितशिरसः कुण्डलगणो झणत्कारैस्तारैः प्रतिवचनमाचष्ट इव ते असौ नासा वंशः तुहिन गिरिवंशध्वजपटि त्वदीयो नेदीयः फलतु फलमस्माकमुचितम् वहत्यन्तर्मुक्ताः शिशिरकरनिश्वासगलितम् समृद्ध्या यत्तासाम् बहिरपि च मुक्ता मणिधरः प्रकृत्या रक्तायाः तव सुदतिदन्तच्छदरुचेः प्रवक्ष्ये सादृश्यम् जनयतु फलम् विद्रुमलता न बिम्बम् तद्बिम्बप्रतिफलनरागादरुणितम् तुलामध्यारोढुम् कथमिव विलज्जेत कलया स्मितज्योत्स्नाजालम् तव वदन चन्द्रस्य पिबताम् चकोराणामासीत् अतिरसतया चञ्चुजडिमा अतस्ते शीतांशोः अमृतलहरीमाम्लरुचयः पिबन्ति स्वच्छन्दम् निशि निशि भृशं काञ्जिकधिया अविश्रान्तं पत्युः गुणगणकथाम्रेडन जपा जपा पुष्पच्छाया तव जननि जिह्वा जयति सा यदग्रासीनायाः स्फटिकदृशदच्छच्छ विमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा रणे चित्वा दैत्यान् अपहृतशिरस्त्रैः कवचिभिः निवृत्तैश्चण्डांश त्रिपुरहर निर्माल्य विमुखैः विशाखेन्द्रोपेन्द्रैः शशिविशदकर्पूरशकला विलीयन्ते मातः
तव वदन ताम्बूल कबलाः विपञ्च्या गायन्ति विविधमपदानं पशुपतेः त्वयारब्धे वक्तुं चलितशिरसा साधुवचने तदीयैर्माधुर्यैः अपलपिततन्त्रीकलरवां निजां वीणां वाणी निचुलयति चोलेन निभृतम् कराग्रेण स्पृष्टं तुहिनगिरिणा वत्सलतया गिरीशेनोदस्तं मुहुरधरपालाकुलतया करग्राह्यं शम्भाः मुखमुकुरवृन्तं गिरिसुते कथङ्कारं ब्रूमः तव चुबुकमौपम्यरहितम् भुजाश्लेषा नित्यं पुरदमयितुः कण्टकवती तव ग्रीवा धत्ते मुखकमलनालश्रियमियम् स्वतश्वेता काला गरुबहुलजम्बालमलिना मृणालीलालित्यं वहति यदधोहारलतिका गले रेखास्तिस्रो गदिगमकगीतैकनिपुणे विवाहव्यानद्धप्रगुणगुणसङ्ख्या प्रतिभुवः विराजन्ते नानाविधमधुररागाकरभुवां त्रयाणां ग्रामाणां स्थितिनियमसीमान इव ते मृणाली मृद्वीनां तव भुजलतानां चतसृणां चतुर्भिः सौन्दर्यं सरसिजभवस्तौति वदनैः नखेभ्यः सन्त्रस्यन् प्रथममथनादन्धकरिपोः चतुर्णां शीर्षाणां सममभयहस्तार्पणधिया नखानामुद्योतैः नवनलिनरागं विहसताम् कराणान्ते कान्तिं कथय कथयामः कथमुमे कयाचिद्वा साम्यं भजतु कलया हन्त कमलं यदि क्रीडल्लक्ष्मीचरणतललाक्षारसचणम् समन्दे विस्कन्दद्विपवदनपीतं स्तनयुगम् तवेदं नः खेदं हरतु सततं प्रस्नुतमुखम् यदा लोक्या शङ्काकुलितहृदयो हासजनकः स्वकुम्भौ हेरम्बः परिमृशति हस्तेन झटिते अमूते वक्षोजौ अमृतरसमाणिक्यकुतुपौ न सन्देहस्पन्दो न गपतिपताके मनसि नः पिबन्तौ तौ यस्मात् अविदितवधूसङ्गरसिकौ कुमारावद्यापि द्विरदवदनक्रौञ्चदलनौ वहत्यम्बस्तम्बेरमदनुजकुम्भप्रकृतिभिः समारब्धां मुक्ता मणिभिरमलां हारलतिकाम् कुचा भोगो बिम्बाधररुचिभिरन्तःशबलिताम् प्रतापव्यामिश्राम् पुरदमयितुः कीर्तिमिव ते तव स्तन्यं मन्ये धरणिधरकन्ये हृदयतः पयः पारावारः परिवहति सारस्वतमिव दयावत्या दत्तं द्रविडशिशुरास्वाद्य तव यत् कवीनां प्रौढानां अजनिकमनीयः कवयिता हरक्रोधज्वाला बलिभिरवलीढेन वपुषा गभीरे तेनाभिसरसि कृतसङ्गो मनसि जः
समुत्तस्थौ तस्मात् अचलतनये धूमलतिका जनस्तां जानीते तव जननि रोमावलिरिति यदेतत्कालिन्दी तनुतरतरङ्गाकृति शिवे कृशे मध्ये किञ्चित् जननि तव यद्भाति सुधियां विमर्दादन्योन्यं कुचकलशयोरन्तरगतम् तनूभूतं व्योम प्रविशति वनाभिं कुहरिणीं स्थिरो गङ्गावर्तः स्तनमुकुलरोमावलिलता कलावालं कुण्डं कुसुमशरतेजोहुतभुजः रतेर्लीलागारं किमपि तव नाभिर्गिरिसुते बिलद्वारं सिद्धेः गिरिशनयनानां विजयते निसर्गक्षीणस्य स्तनतटभरेण क्लमजुषो न मन्मूर्तेर्नारीतिलकशनकैस्त्रुट्यत इव चिरन्ते मध्यस्य त्रुटिततटिनीतीरतरुणा समावस्थास्थेम्नो भवतु कुशलं शैलतनये कुचौ सद्यस्विद्यत्तटघटितकूर्पासभिदुरौ कषन्तौ दोर्मूले कनककलशाभौ कलयत तवत्रातुं भङ्गात् अलमिति वलग्नं तनुभुव त्रिधानद्धं देवि त्रिवलिलवलीवल्लिभिरिव गुरुत्वं विस्तारं क्षितिधरपतिः पार्वती निजात् नितम्बादाच्छिद्यत्वयि हरणरूपेण निदधे अतस्ते विस्तीर्णो गुरुरयमशेषां वसुमतीं नितम्बप्राग्भारः स्थगयति लघुत्वं नयति च करीन्द्राणां शुण्डां कनककदलीकाण्डपटलीम् उभाभ्यामूरुभ्याम् उभयमपि निर्जित्य भवति सुवृत्ताभ्यां पत्युः प्रणतिकठिनाभ्यां गिरिसुते विधिघ्ने जानुभ्यां विबुधकरिकुम्भद्वयमसि पराजेतुं रुद्रं द्विगुणशरगर्भौ गिरिसुते दिशङ्गौ जङ्घेते विषमविशिखो बाढमकृता यदग्रे दृश्यन्ते दशशरफलाः पादयुगली नखाग्रच्छद्मानः सुरमकुटशाणैकनिशिताः श्रुतीनां मूर्धानो दधति तव यौ शेखरतया ममाप्येतौ मातः शिरसि दयया धेहि चरणौ ययोः पाद्यं पाथः पशुपतिजटाजूटतटिनी ययोर्लाक्षा लक्ष्मीः अरुणहरिचूडामणिरुचिः नमो वाकं ब्रूमो नयनरमणीयाय पदयोः तवास्मै द्वन्द्वाय स्फुटरुचिरसालक्तकवते असूयत्यत्यन्तं यदभिहननाय स्पृहयते पशूनामीशानः प्रमदवनकङ्केलितरवे मृषा कृत्वा गोत्रस्खलनमथ वैलक्ष्यनमितं ललाटे भर्तारं चरणकमले ताडयति ते चिरादन्तशल्यं दहनकृतमुन्मूलितवता तुलाकोटिक्वाणैः किलिकिलितमीशानरिपुणा हिमानी हन्तव्यं
हिमगिरि निवासैक चतुरौ निशायां निद्राणम् निशिचरमभागे च विशदौ वरं लक्ष्मी पात्रं श्रियमति सृजन्तौ समयिनां सरोजं त्वत्पादौ जननि जयतश्चित्रमिह किम् पदं ते कीर्तिनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा बाहुभ्याम् उपयमनकाले पुरभिदा यदादाय न्यस्तं दृशदिदयमानेन मनसा नखैर्नाकस्त्रीणां करकमलसङ्कोचशशिभिः तरूणां दिव्यानां हसत इव ते चण्डिचरणौ फलानि स्वस्थेभ्यः किसलयकराग्रेण ददताम् दरिद्रेभ्यो भद्राम् श्रियमनिशमन्हाय ददतौ ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशीम् अमन्दं सौन्दर्यप्रकरमकरन्दं विकिरति तवास्मिन् मन्दारस्तबकसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणषट्चरणताम् पदन्यासक्रीडा परिचयमिवारब्धु मनसः स्खलन्तस्ते खेलम् भवनकलहंसा न जहति अतस्तेषां शिक्षां सुहगमणिमञ्जीररणितच्छलादाचक्षाणम् चरणकमलं चारुचरिते गतास्ते मञ्चत्वं द्रुहिणहरिरुद्रेश्वरभृतः शिवस्वच्छच्छाया घटितकपटप्रच्छदपटः त्वदीयानां भासां प्रतिफलनरागारुणतया शरीरी शृङ्गारो रस इव दृशां दोग्धिकुतुकम् अराला केशेषु प्रकृति सरला मन्दहसिते शिरीशाभा चित्ते दृषदुपलशोभा कुचतटे भृशं तन्वी मध्ये पृथुरुरसि चारोह विषये जगत्रातुं शम्भो जयति करुणा काचिदरुणा कलङ्कः कस्तूरी रजनिकरबिम्बं जलमयम् कलाभिः कर्पूरैः मरकतकरण्डं निबिडितम् अतस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरम् विधिर्भूयो भूयो निबिडयति नूनं तव कृते पुरा रातेरन्तः पुरमसि ततस्त्वच्चरणयोः सपर्या मर्यादा तरलकरणा नाम सुलभा तथा ह्येते नीताः शतमखमुखा सिद्धिमतुलाम् तव द्वारोपान्तस्थितिभिरणिमाद्याभिरमराः कलत्रं वैधात्रं कति कति भजन्ते न कवयः श्रियो देव्याः को वा न भवति पतिः कैरपि धनैः महादेवं हित्वा तव सति सती नाम चरमे कुचाभ्यामासङ्गः कुरवकतरोरप्यसुलभः गिरामाहुर्देवीं द्रुहिण गृहिणीमागमविदो हरेः पत्नीं पद्मां हरसहचरीमद्रितनयाम् तुरीया कापि त्वं दुरधिगमनि सीममहिमा महामाया विश्वं
भ्रमयसि परब्रह्म महिषि कदा काले मातः कथय कलितालक्तकरसम् पिबेयं विद्यार्थी तव चरणनिर्णेजनजलम् प्रकृत्या मूकानाम् अपि च कविता कारणतया कदा धत्ते वाणी मुखकमलताम्बूलरसताम् सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते रतेः पातिव्रत्यम् शिथिलयति रम्येण वपुषा चिरञ्जीवन्नेव क्षपितपशुपाशव्यतिकरः परानन्दाभिख्यम् रसयति रसम् त्वद्भजनवान् प्रदीपज्वालाभिः दिवसकरनीराजनविधिः सुधासूतेश्चन्द्रोपलजललवैरर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणम् त्वदीयाभिर्वाग्भिः तव जननि वाचां स्तुतिरियम् त्वदीयाभिर्वाग्भिः तव जननि वाचां स्तुतिरियम् त्वदीयाभिर्वाग्भिः तव जननि वाचां स्तुतिरियम्।